गंगा इत्याख्यम् अभियानान्तर्गतं विगतासु 12 होरासु यूक्रेन देशात् परिस्थितिबद्धाः सप्तशतसंख्याकाः भारतीय नागरिकाः स्वदेशं सम्प्राप्ताः। मुम्बय्यां वायुयानेन अपि च दिल्ल्यां 3 विमानैः आगतानां छात्राणां केन्द्रीयमन्त्रिणः स्वागतं कृतवन्तः। इस्राएल देशस्य प्रधानमन्त्री नेफ्ताली बेनेट इत्येषः मॉस्को नगरे रूसस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्येतेन सह मेलनं कृतवान्। यूक्रेन संकट विषये च चर्चाम् अपि कृतवान्। प्रधानमंत्री नरेंद्र मोदी अद्य पुणे मेट्रो रेल परियोजनायाः उद्घाटनं करिष्यति। विभिन्न विकास परियोजनानां शुभारम्भं करिष्यति। नैकासाञ्च आधारशिलां स्थापयिष्यति। पुणे महानगरपालिका परिसरे श्री छत्रपति शिवाजी महाराजस्य प्रतिमायाः अनावरणम् अपि करिष्यति। अपि च सिम्बायोसिस् विश्वविद्यालयस्य स्वर्णजयन्ती समारोहस्य शुभारम्भम् अपि करिष्यति। उत्तर प्रदेशे श्वः विधानसभा निर्वाचनस्य सप्तमाय अन्तिमाय च चरणाय मतदानं भविष्यति। 9 जनपदानां 54 निर्वाचनक्षेत्रेषु मतदानं भविष्यति। अस्मिन् चरणे आहत्य 13,600 प्रत्याशिनः सन्ति। अपि च क्रीडावार्तासु भारत श्रीलंका दलयोर्मध्ये प्रवर्तमानायाः निकषस्पर्धायाः द्वितीयदिवसावसानं यावत् श्रीलंका दलं 4 क्रीडकानां हानिः पुरस्सरम् 8,100 धावनाङ्कान् समधिगतवत्। इतः प्राक् भारतदलं 8 क्रीडकानां हानिः पुरस्सरं 74,500 धावनाङ्कान् समधिगतवत्। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। ऑपरेशन गंगा इत्येतत् अभियानस्य अन्तर्गतं गो एयर इत्येतस्य समवायस्य वायुयानम् अद्य बुडापेस्टतः 63,100 संख्याकान् भारतीय छात्रान् भारतं प्रत्यानीतवत्। एते भारतीय छात्राः यूक्रेन देशे परिस्थितिबद्धाः आसन्। केन्द्रीय श्रमवृत्ति मंत्री भूपेन्द्र यादवः छात्राणां विमानपत्तने स्वागतं विहितवान्। यूक्रेन देशे परिस्थितिबद्धान् भारतीय नागरिकान् स्वदेशं प्रत्यानेतुम् ऑपरेशन गंगा इत्येतत् अभियानं युद्धस्तरे प्रचाल्यते। एतस्मिन् एव अभियाने 82,100 संख्याकाः जनाः रविवासरे रोमानियातः मुम्बई नगरं सम्प्राप्ताः। ध्यानास्पदं तथ्यम् इदं यत् एयर इंडिया एक्सप्रेस इत्येतस्य समवायस्य वायुयानं शनिवासरे रोमानियायाः राजधानीं बुखारेस्ट इत्येताम् अगच्छत्। केन्द्रीय राज्य पंचायती राज मंत्री कपिल पाटिलः छत्रपति शिवाजी अन्ताराष्ट्रिय विमानपत्तने भारतीय नागरिकाणां स्वागतं विहितवान्। तेन यूक्रेनतः आगतैः छात्रैः सह वार्ताम् अपि कृता। ऑपरेशन गंगा इत्येतत् अभियानस्य अन्तर्गतं एयर एशिया इत्येतस्य समवायस्य वायुयानम् अद्य बुडापेस्टतः 57,100 संख्याकान् भारतीय छात्रान् भारतं प्रत्यानीतवत्। एते भारतीय छात्राः यूक्रेन देशे परिस्थितिबद्धाः आसन्। केन्द्रीय सामाजिक न्यायाधिकारिता मंत्री वीरेन्द्र कुमारः छात्राणां विमानपत्तने स्वागतं विहितवान्। ऑपरेशन गंगा इत्येतत् अभियानस्य अन्तर्गतं इंडिगो इत्येतस्य समवायस्य वायुयानम् अद्य स्लोवाकियातः 54,100 संख्याकान् भारतीय छात्रान् भारतं प्रत्यानीतवत्। केन्द्रीय रसायनोर्वरक राज्यमंत्री भगवंत खुबाः छात्राणां विमानपत्तने स्वागतं विहितवान्। प्रधानमंत्री नरेंद्र मोदी यह यूक्रेन प्रकरणम् आलक्ष्य एकम् उच्चस्तरीयोपवेशनं कृतवान्। उपवेशने केन्द्रीय मंत्री डॉक्टर एस जयशंकरः, पीयूष गोयलः, राष्ट्रीय सुरक्षा परामर्शदाता अजित डोभालः, विदेश सचिवः हर्षवर्धन श्रृंखलाः अपि च अन्य वरिष्ठाधिकारिणः सम्मिलिताः आसन्। प्रधानमंत्री यूक्रेन संकटम् आलक्ष्य
अनवरतरूपेण उच्चस्तरीयोपवेशनानि करोति। प्रधानमन्त्री उपवेशनकाले यूक्रेन देशे परिस्थितिबद्धान् भारतीय नागरिकान् स्वदेशं प्रत्यानेतुं प्रचाल्यमानस्य ऑपरेशन गंगा इत्येतत् अभियानस्य समीक्षां कृतवान्। यूक्रेन देशस्य पिसोचिन क्षेत्रात् परिस्थितिबद्धान् 98,200 संख्याकाः भारतीय छात्राः सुरक्षितरूपेण निष्कासिताः। भारतीय दूतावासेन सूचितं यत् छात्रैः सह सम्पर्कः एव भविष्यति। छात्राणां सुरक्षा एव अस्माकं प्राथमिकता अस्ति। दूतावासेन कथितं यत् सुरक्षिताः भवेयुः, सुदृढाः भवेयुः। ध्यानास्पदं तथ्यम् इदं यत् विदेश मन्त्रालयेन खारकीवस्य पिसोचिन क्षेत्रे भारतीय छात्राणां निष्कासनार्थं बस यानानां व्यवस्था अपि कृता। इस्राएल देशस्य प्रधानमन्त्री नेफ्ताली बेनेट इत्येषः मॉस्को नगरे रूसस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्येतेन सह मेलनं कृतवान्। यूक्रेन संकट विषये च चर्चाम् अपि कृतवान्। इस्राएल देशेन रूस यूक्रेन देशयोः मध्ये मध्यस्थतायाः कृते निवेदनम् अपि कृतम् अस्ति। यद्यपि अधिकारिणः एतस्याः मध्यस्थतायाः सफलतायै आशावादिनः न सन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य पुणे मेट्रो रेल परियोजनायाः लोकार्पणं करिष्यति। एतत् अतिरिच्य असौ तत्र नैकाः विकास परियोजनाः अपि समुद्घाटयिष्यति। नैकासाञ्च आधारशिलाम् अपि स्थापयिष्यति। श्री मोदी पुणे महानगरपालिका परिसरे श्री छत्रपति शिवाजी महाराज्ञः प्रतिमायाः अनावरणम् अपि करिष्यति। अवधेयास्पदं तथ्यमिदम् अस्ति यत् प्रधानमन्त्री अस्य शताब्दस्य 16 वर्षे डिसेम्बर मासस्य 24 दिनाङ्के पुणे मेट्रो रेल परियोजनायाः आधारशिलां न्यस्तवान् आसीत्। अस्याः परियोजनायाः आहत्य दूरी 32 किलोमीटर मिता वर्तते, यस्यां 12 किलोमीटर मितस्य मेट्रो खण्डस्य अद्य प्रधानमन्त्री उद्घाटनं करिष्यति। एतदर्थं 411,000 कोटि रूप्यकाणां राशिव्ययः भविष्यति। प्रधानमन्त्री गरवारे मेट्रो स्थानके एकस्याः प्रदर्शन्याः उद्घाटनम् अपि करिष्यति। एतद् अनन्तरम् असौ सिम्बायोसिस् विश्वविद्यालयस्य स्वर्णजयन्ती समारोहस्य शुभारम्भम् अपि करिष्यति। उत्तरप्रदेशे श्वः विधानसभा निर्वाचनस्य सप्तमाय अन्तिमाय च चरणाय मतदानं भविष्यति। अस्मिन् चरणे मऊ, आजमगढ़, जौनपुर, गाजीपुर, वाराणसी, चंदौली, मिर्जापुर, सोनभद्र, भदोही इत्येतेषां 9 जनपदानां 54 निर्वाचनक्षेत्रेषु मतदानं भविष्यति। स्पर्धाङ्गणे आहत्य 13,600 प्रत्याशिनः सन्ति। अन्तिमचरणाय नैर्वाचनिक प्रचारः यः समाप्तः अभवत्। मणिपुरे विधानसभा निर्वाचनस्य द्वितीयाय अन्तिमाय च चरणाय यः मतदानम् अभवत्। एतस्मिन् चरणे 6 जनपदानां 22 आसनेभ्यः 2 महिले समेत्य 92 प्रत्याशिनः स्पर्धाङ्गणे आसीत्। मणिपुरे अन्तिम चरणस्य निर्वाचने 92 प्रत्याशिषु भाजपा दलस्य 22, कांग्रेस दलस्य 18, एनपीपी एनपीएफ दलाभ्यां 10 आसनेषु प्रत्याशिनः समुद्घोषिताः सन्ति। मणिपुरे 4,9.78% यावत् मतदानानि पञ्जीकृतानि। केन्द्रीय गृहमंत्री भाजपा दलस्य वरिष्ठः नेता अमित शाह उक्तवान् यत् 4 राज्येषु पुनरेकवारं भाजपा दलस्य प्रशासनस्य निर्माणं भविष्यति। सः प्रत्यपादयत् यत् पंजाबे भाजपा दलं स्वीय स्थितिः सुदृढीकरिष्यति। वयं प्रथमवारं पंजाबे संयुतौ बृहत्तमदलत्वेन निर्वाचनं सम्मुखीकृतवन्तः। असौ उक्तवान् यत् भाजपा दलाय निर्वाचनं लोकतन्त्रस्य तादृशं पर्व विद्यते यस्मिन् शासनं नैव अपितु राष्ट्रजनसामान्यानां च विकासकार्यं महत्वपूर्णं विद्यते। 5 राज्यों के चुनाव में भारतीय जनता पार्टी ने एक वैज्ञानिक तरीके से वेल ऑर्गेनाइज कैंपेन कर जनसंपर्क का ये लोकतंत्र के महोत्सव में बहुत अच्छा और सफल प्रयास किया है। चुनाव हमारे लिए सिर्फ सरकार बनाने का मौका नहीं होता है। हमारी आइडियोलॉजी, हमारे विचारधारा के प्रमुख मुद्दे, हमारी चुनी हुई सरकारों की कामगिरी, ये जनता तक पहुंचाना और जनता की समस्याओं को सुनकर
जब नई सरकारें बनती हैं तब इसके आधार पर नीति निर्धारण कर ये समस्याओं के समाधान की दिशा में जाना। भाजपाध्यक्षः जगत् प्रकाश नड्डा उक्तवान् यत् निर्वाचने भाजपादलस्य प्रमुखविषयः विद्यते प्रत्येकक्षेत्रेषु अन्तिमस्थितौ विद्यमानानां जनानां विकासः। असौ प्रत्यपादयत् यत् पञ्चराज्येषु विधीयमानेषु निर्वाचनेषु प्रधानमन्त्रिणा मोदिना देशस्य विकासाय कृतानां कार्याणां समर्थनं जनसामान्यं करोति। चुनाव में हम सबका मुद्दा एम्पावरमेंट, सशक्तिकरण, महिला का सशक्तिकरण, युवा का सशक्तिकरण, किसानों का सशक्तिकरण और गांव, गरीब, वंचित, पीड़ित, शोषित, दलित और समाज के अंतिम पायदान पर जो खड़ा व्यक्ति है उसका सशक्तिकरण का मुद्दा इस चुनाव में हम सबके लिए रहा है। और जिस तरीके से प्रधानमंत्री जी ने गरीब, गांव, वंचित, पीड़ित, शोषित, दलित, अंतिम पायदान पर खड़े व्यक्ति का सशक्तिकरण किया है, उसका बहुत ही सकारात्मक रिस्पॉन्स हमको देखने को मिला चुनाव के दृष्टि से। नौसैन्य बलेन यह INS चेन्नई इत्यतः ब्रह्मोस अत्याधुनिक प्रक्षेप्यास्त्रस्य सफल परीक्षणम् अनुष्ठितम्। प्रक्षेप्यास्त्रमिदं जटिलपथि गच्छन् लक्ष्यं सर्वतोदृशा साधयति। अनया उपलब्धया नौसैन्य बलेन आवश्यकतानुसारं सागरात् दूरं स्थलेष्वपि लक्ष्यभेदन क्षमता अधिगता। ब्रह्मोस अत्याधुनिक प्रक्षेप्यास्त्रम् अथ च INS चेन्नई इत्येषः स्वदेशे एव निर्मितः। एतस्मिन् अत्याधुनिक भारतीय प्रक्षेप्यास्त्राणां पोतनिर्माण प्रविधेः च उपयोगः अभवत्। अनेन हि नौसैन्य बलेन आत्मनिर्भर भारताभियाने मेक इन इंडिया इत्येतस्मिन् पदक्षेपे च महत्वपूर्णं योगदानं कृतम् अस्ति। देशे राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 80,08,70,100 कोरोनारोधि सूच्यौषधानि जनेभ्यः प्रदत्तानि। केंद्रीय स्वास्थ्य मंत्री मनसुख मांडवीयाः उक्तवान् यत् यः 23,000,000 लक्षम् एतानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। भारत श्रीलंका दलयोर्मध्ये प्रवर्तमानायाः निकषस्पर्धायाः द्वितीय दिवसावसानं यावत् श्रीलंका दलं 4 क्रीडकानां हानिः पुरस्सरम् 8,100 धावनाङ्कान् समधिगतवत्। इतः प्राक् भारतदलम् 8 क्रीडकानां हानिः पुरस्सरं 74,500 धावनाङ्कान् समधिगतवत्। भारतीय पक्षतः रवीन्द्र जडेजा सर्वाधिकं 75,100 धावनाङ्कान् समर्ज्य अविजितः आसीत्। प्रत्युत्तरे श्रीलंकादलेन 8,100 धावनाङ्काः समधिगताः। तस्य 4 क्रीडकाः क्रीडातः बहिष्कृताः सन्ति। भारतीय पक्षतः आर अश्विन क्रीडकद्वयं रवीन्द्रः जडेजा एकं जसप्रीत बुमराह च एकं क्रीडकं क्रीडातः बहिष्कृतवान् अस्ति। अस्यां निकषस्पर्धायां भारतम् अतीव सुदृढं स्थितौ विद्यते। प्रियाः दर्शकाः, वार्तावली इति संस्कृत साप्ताहिक कार्यक्रमस्य प्रसारणम् अस्य वार्ता संस्करणस्य अनन्तरं 7:30 भविष्यति। मौनं सर्वार्थ साधनम्। ओडिशा राज्ये बेरहामपुर नाम स्थाने अथ पुर्यामपि वेदपाठशाला द्वयं शोभते तराम्। सङ्गणकार्थं किम् अपेक्षितं? नियमाः तत्र पूर्णरूपेण संस्कृताः स्युः, संस्कृता इति परिष्कृताः स्युः। नियमे कापि त्रुटिः न स्यात्। यतोहि यन्त्रं सङ्गणकं किम् अस्ति? यन्त्रम् अस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।